ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಕಾರ್ತಿಕ ಮಾಸದ ಮೊದಲನೇ ಗುರುವಾರ ಮತ್ತು ಇವತ್ತು ನಾವು ಗುರು ರಾಘವೇಂದ್ರರ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈಗ ನೀವು ಯೋಚಿಸ್ತಿರ್ಬೋದು, ಗುರು ರಾಘವೇಂದ್ರರಿಗೂ ಕಾರ್ತಿಕ ಮಾಸಕ್ಕೂ ಏನು ಸಂಬಂಧ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಉತ್ತರ ಏನಂದ್ರೆ, ಗುರು ರಾಘವೇಂದ್ರರು ಶ್ರೀ ವಿಷ್ಣು ದೇವರದ್ದೇ ಅಂಶ ಮತ್ತು ಕಾರ್ತಿಕ ಮಾಸದಲ್ಲಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು. ಹಾಗಾಗಿ ಇವತ್ತು ನಾನು ಗುರು ರಾಘವೇಂದ್ರರ ಒಂದು ಅಪರೂಪದ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಪೂರ್ಣಬೋಧ ಮಂತ್ರ. ಗುರುರಾಯರನ್ನು ಪೂರ್ಣಬೋಧ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಗುರುರಾಯರ ಮಹಾನ್ ಭಕ್ತರಾದ ಶ್ರೀ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ ಮಲಗುವ ಮುಂಚೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ, ನೀವು ಮಾಡಿದ ಪಾಪದ ಜೊತೆ ನಿಮ್ಮ ಮನೆಯವರು ಮಾಡಿದ ಪಾಪಗಳು ಕೂಡ ನಾಶವಾಗುತ್ತವೆ, ಮನದಾಸೆಗಳು ಈಡೇರುತ್ತವೆ, ದುಃಖ ನೋವು ನಾಶವಾಗುತ್ತವೆ, ಶಾಪದ ದುಷ್ಪ್ರಭಾವ ಕಡಿಮೆಯಾಗುತ್ತದೆ, ನವಗ್ರಹ ದೋಷ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ದುಷ್ತಾಪತ್ರಯ, ಅಂದರೆ ಘೋರ ಮಹಾಭಯಂಕರ ತಾಪತ್ರಯಗಳು ಕೂಡ ತುಂಬಾ ಬೇಗ ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಮನಸ್ಸಿಗೆ ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ. ಈ ಮಂತ್ರವು ಹಲವಾರು ಜನರಿಗೆ ಫಲವನ್ನು ಕೊಟ್ಟಿದೆ. ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದ್ರೆ ಗುರುಭಕ್ತಿ ಹೆಚ್ಚಾಗ್ತದೆ ಮತ್ತು ಮೋಕ್ಷವು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಗೌತಮ ಬುದ್ಧರು ಅರಮನೆ ಬಿಟ್ಟ ನಂತರ ಎಷ್ಟು ವರ್ಷಗಳ ಕಾಲ ಆಹಾರ ಸೇವಿಸಲಿಲ್ಲ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ 6. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವಿಜಯಲಕ್ಷ್ಮಿ. ವಿಜಯಲಕ್ಷ್ಮಿ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಪೂರ್ಣಬೋಧ ಎಂದರೇನು? ಎ ಸಂಪೂರ್ಣ ಜ್ಞಾನ, ಬಿ ಸಂಪೂರ್ಣ ಮುಕ್ತಿ, ಸಿ ಸಂಪೂರ್ಣ ಸಂಪತ್ತು, ಡಿ ಸಂಪೂರ್ಣ ದೇವಾಲಯ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಪೂರ್ಣಬೋಧ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಪೂರ್ಣಬೋಧಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಅಗರಬತ್ತಿಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ, ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿಯನ್ನು ಖರೀದಿಸಬಹುದು. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಶ್ರೀ ಪೂರ್ಣಬೋಧ ಗುರುತೀರ್ಥ ಪಯೋಬ್ಧಿಪಾರಾ ಕಾಮಾರಿಮಾಕ್ಷ ವಿಷಮಾಕ್ಷ ಶಿರಃ ಸ್ಪೃಶಂತಿ ಪೂರ್ವೋತ್ತರಾಮಿತ ತರಂಗ ಚರತ್ಸು ಹಂಸಾ ದೇವಾಳಿ ಸೇವಿತ ಪರಾಂಘ್ರಿ ಪಯೋಜಲಗ್ನಾ. ಶ್ರೀ ಪೂರ್ಣಬೋಧ ಗುರುತೀರ್ಥ ಪಯೋಬ್ಧಿಪಾರಾ ಕಾಮಾರಿಮಾಕ್ಷ ವಿಷಮಾಕ್ಷ ಶಿರಃ ಸ್ಪೃಶಂತಿ ಪೂರ್ವೋತ್ತರಾಮಿತ ತರಂಗ ಚರತ್ಸು ಹಂಸಾ ದೇವಾಳಿ ಸೇವಿತ ಪರಾಂಘ್ರಿ ಪಯೋಜಲಗ್ನಾ. ಶ್ರೀ ಪೂರ್ಣಬೋಧ ಗುರುತೀರ್ಥ ಪಯೋಬ್ಧಿಪಾರಾ ಕಾಮಾರಿಮಾಕ್ಷ ವಿಷಮಾಕ್ಷ ಶಿರಃ ಸ್ಪೃಶಂತಿ ಪೂರ್ವೋತ್ತರಾಮಿತ ತರಂಗ ಚರತ್ಸು ಹಂಸಾ ದೇವಾಳಿ ಸೇವಿತ ಪರಾಂಘ್ರಿ ಪಯೋಜಲಗ್ನಾ. ಶ್ರೀ ಪೂರ್ಣಬೋಧ ಗುರುತೀರ್ಥ ಪಯೋಬ್ಧಿಪಾರಾ ಕಾಮಾರಿಮಾಕ್ಷ ವಿಷಮಾಕ್ಷ ಶಿರಃ ಸ್ಪೃಶಂತಿ ಪೂರ್ವೋತ್ತರಾಮಿತ ತರಂಗ ಚರತ್ಸು ಹಂಸಾ ದೇವಾಳಿ ಸೇವಿತ ಪರಾಂಘ್ರಿ ಪಯೋಜಲಗ್ನಾ. ಶ್ರೀ ಪೂರ್ಣಬೋಧ ಗುರುತೀರ್ಥ ಪಯೋಬ್ಧಿಪಾರಾ ಕಾಮಾರಿಮಾಕ್ಷ ವಿಷಮಾಕ್ಷ ಶಿರಃ ಸ್ಪೃಶಂತಿ ಪೂರ್ವೋತ್ತರಾಮಿತ ತರಂಗ ಚರತ್ಸು ಹಂಸಾ. देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्ष विषमाक्ष शिरः स्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सुहंसा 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 देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्ष विषमाक्ष शिरः स्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सुहंसा। देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्ष विषमाक्ष शिरः स्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सुहंसा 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 देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्ष विषमाक्ष शिरः स्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सुहंसा। देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरः स्पृशन्ती पूर्वोत्तरामिततरङ्गचरत्सुहंसा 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 देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरः स्पृशन्ती पूर्वोत्तरामिततरङ्गचरत्सुहंसा। देवाळिसेवितपराङ्घ्रिपयोजलग्ना। श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा। कामारिमाक्ष विषमाक्ष शिरः स्पृशन्ती। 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 पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरः स्पृशन्ति। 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 पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्ष विषमाक्ष शिरः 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 स्पृशन्ति। पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरः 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 स्पृशन्ति। पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवाळिसेवितपराङ्घ्रिपयोजलग्ना श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्ष विषमाक्ष शिरः स्पृशन्ति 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 पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवाळिसेवितपराङ्घ्रिपयोजलग्ना।